Namaste devotees. In this video we have chanted a very powerful Lord Surya mantra. This is a very rare mantra and this mantra is told by Muni Shatanika. By listening to this powerful mantra, all types of sins and miseries will be destroyed. Sampath, that is wealth, will be obtained, and Kamita Phala, that is desires, will be fulfilled. Listen to this mantra for continuous 48 days and see the miracle happen. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Namo Surya Devaya. सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सम्पद्यन्ते यथा कामा सर्व एव यथेप्सिताः। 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 सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम्। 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 सम्पद्यन्ते यथा कामा सर्व एव यथेप्सिताः। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं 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 सम्पद्यन्ते यथा कामा सर्व एव यथेप्सिताः। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् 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 सम्पद्यन्ते यथा कामा सर्व एव यथेप्सिताः।